श्रीविष्णुवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषः सततोऽस्मितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवर्णमस्यश्च यजमानस्तमेव च अनादिविधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवर्णित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महाभूतं सर्वभूतोपस्थं एष मे सर्वधर्माणां धर्मो विधर्मोऽहः यद्वाक्या पुण्डरीकाक्षं सवैरच्चेत् सर्वदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यत्परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यज्ञपिता यतः सर्वाणि भूतानि भवति यातियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रज्ञे शृणु पापभयापहं यानि नामानि गौणानि विद्यातानि महात्मनः ऋषिभिर्परिगीतानि तानि वक्ष्यामि बोधये ऋषीणां सहस्रस्य वेदव्यासो महाऋषिः चन्द्रोदशरथः देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य साध्यं देवी निरुच्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यात्मं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवः अमृतांशोद्भवो मातृबीजं देवकीनन्दनस्वस्तेति शक्तिः उद्भवं शोभनो देव इति परो मन्त्रः शङ्खवृन्दन्ती चक्री जगीरथं सान्धतत्त्वा गदाधरं शस्त्रं गदाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामा सामकः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाकृत्तासनस्तस्फटिकमणिविभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुण्डपीयूषवक्षैः आनन्देन पुर्यानलिनलिनगदा शङ्खपाणिं मुकुन्दः भूपालौ यस्य नाभिर्विरसन्दस्य सूर्योचने जने कन्नावासा शिरोजोपमहिलानो यस्य वाप्तेयमप्ति अन्तस्तं यस्य विश्वं सुरनरकगो भोगिगन्धर्वदैजै चित्रं ब्रह्म्यते तं त्रिभुवनभूषणं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं कमलसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगियुज्ञानगम्यं वन्दे विष्णुं भवभयहरं सकललोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीशिवसाङ्गं कौस्तुभोर्वासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेषणं सहारकक्षस्थलशोभि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य एव सिंहासनोपरि आसीनवं पुनस्याममायताक्षमलं कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ओम् विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्र
वेदो वेदांगो वेदवित्तरि लोकाध्यक्ष सदाध्यक्ष धर्माध्यक्ष पुत्रः चतुरात्मा चतुर्योग चतुर्भुज चतुर्भुज गाणेश्वर भोजनं भोक्ता सहिष्णुतेराजः अनघो विजयो चेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्राप्यो अमोघसुचिरुचिरः अतीन्द्रियसङ्गसद्गुरुलात्माद्यमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधु अतुल्यो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महासिद्धिर्महामृतिः अनिर्देशो श्रीमान् मे आत्मा महादुर्लि महेश्वासो महीकर्ता श्रीनिवासः सदा मृतिः अनिरुद्धसुरानन्दो गोविन्दो गोविन्दापतिः मरीचेशमनोहंस सुवर्णो भुजगोत्तमः हिरण्यनाभकः प्रजापतिः अमृतं सर्वदृक्सन्धा सद्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रद्धि वाचस्पतिर्भारती अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा समृद्ध सम्प्रबद्धः अहस्मसदो वह्नि अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वविभुः सत्कृता सत्कृतः साधु जन्मनारायणो नरः असंख्येयो प्रणीयात्मा विशिष्टशिष्टगुच्यते सिद्धार्थ सिद्धसंकल्प सिद्धिद सिद्धिसाधनः वृषाही वृषभो विष्णु वृषभल्पावशोदयः वर्धनो वर्धमानस्य विविक्तश्रुतिसागरः सुबुधोदुत्तरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः सिद्धिविष्टप्रकाशनः ओजस्तेजो ज्योतिधरः प्रकाशात्मा प्रतापनः बुद्धसाक्षाक्षरो मन्त्रश्चन्द्रांशुर्भास्करज्योतिः अमृतांशोद्भवो भानुशतविद्युत्सुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यपवर्णाद पवनः पावनो नरः कामः कामकृत्कामः कामकामप्रदप्रभुः युगादियुगावर्तो नैकमायो महासनः अतुष्यो व्यक्तरूपस्य सहस्रतितनमजित् ईश्वरो विशिष्टशिष्टैश्च शिखण्डीनंशोषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रणितः प्राणः प्राणदो वासमानुजः अपानीरविष्टानः अप्रमत्तं प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो आविदेवः पुरन्दरः अशोकस्तारणस्तारः सूरसौरचरेश्वरः अनुकूलशतावत्ता पद्मीमन्मरीक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भशरीरवृत् महेन्द्रो रुद्रात्मा महाक्षोभरध्वजः अतुलशो भीमा समयज्ञो हरिणः सर्वरक्षणरक्षण्यो लक्ष्मीवां समितिल्यः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो कलियुगमनरासनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानतो ध्रुवः परद्धीकरणमस्पष्टः पुष्टपुष्टसुभेषणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठं पुरुष प्राण प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोषधः ऋतुसुदर्शनकाल परमेश्वरी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणं बीजमव्ययम् नादो नन्दो महाकोशो महाभोगो महाधनः अनिर्विघ्नस्तविष्णुः धर्मयुगो महामङ्गः नक्षत्रनेमि विनक्षत्रे श्यामः श्यामसमीनः यज्ञयुज्यो महेन्द्रश्च तपसत्रं सतामगलिः सर्वदर्शी निरुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् श्रुतस्फुटसूक्ष्म सुघोषस्फुटस्फुटः
सततक्षरमक्षरम् अभिज्ञाता सहस्रांशो विधाता पुत्रलक्षणः गवस्विने विश्वस्वस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवपुत्रुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरपूर्वोक्ता कपित्रो भूविलक्षणः सोमो सोमः पुरुषोत्तमः विनयोचे सच्चसन्तो दासारदासाप्रतापतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्बो निधिरनन्तात्मा महादधिसयोन्नकः अजो महारस्वाभावो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षिकव्याचार्य पुत्रमेदिनीपतिः त्रिवरसिद्धसाध्यक्ष महासुभकृतामतुल महावराहो गोविन्द सुषेणकनकाम्बरी गुह्यो गभीरो गहनो उत्तरचक्रगणाधर वेदास्वाङ्गो जितकृष्णो दृढसङ्कर्षणो चता वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवानन्दी वनमाली हरायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसप्तमः सुधन्वा कण्ठपरशुद्धारुणो द्रविणप्रदः दिव्यासो वाचस्पतिरयोनिजः त्रिसामासामगसामा निर्माणं संन्यासरुच्चमशान्तो निष्ठा शान्तिपरायणः सुभावनसनस्पष्ट कुमुदकुवलेशयः गोविन्दो गोपतिर्गोप्ता वृषाक्षो वृषप्रिया अनिवृत्तिनिवृत्तात्मा संक्षेप्ता क्षेमकच्चिवः श्रीवत्सवक्षा श्रीनिवास श्रीपति श्रीमतामरः श्रीधश्रीनिवास श्रीनिधि श्रीमहामनः श्रीधरश्रीकरश्रेया श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्कस्यवानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सङ्कीर्तिसिद्धसंशयः उदीर्णसर्वचक्षुर्गणितसहस्रः भूषयो भूषणो भूते विशोकशोकनाशनः अच्छिष्मानच्चितं कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रजगामविक्रमः कारणेमिनिहा वीर सौरिसूरजनेश्वरः विलोकात्मा त्रिलोकेश देशवद्देशः बलिः कामदेव कामपाल कामी कान्तकृतागमः अनिर्देशो भूविष्णो वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मा ब्रह्मं ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महारगः महाकृतिर्महायज्ञो महायज्ञो महाबलिः सव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुररिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्णकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनामयः सत्प्रति सत्ता सद्भूति सत्परायणः सूरसेनो यदुश्रेष्ठ सन्निवासस्त्रियाणः भूतावासो वासुदेव सर्वासुनिलयवनलः दर्पः दर्पतो दुर्गरोधापराजितः विश्वमूर्तिर्महामूर्तिर्तीर्थमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सहमूर्तिसहायः एको नैकसहकर्यं यत्तदमनन्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली वीरः वृषभः शून्यो मृतासीरचस्यः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधदो प्रज्ञा सत्यमेधाधराधरः तेजो वृषो ज्युतिधरः सर्वशस्त्रमुखाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मौद्रिक् चतुर्बाहु चतुर्व्यूढः चतुर्दली चतुरात्मा चतुर्भाव चतुर्वेदविवेकवान् समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गोल्लभासो दुरायणः सुभावो लोकसारः सुगतदुस्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवो सुन्दरो सुन्दरनाभसुलोचनः अरगो वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्ष
सर्वश्रोत्र सर्वभागेश्वरेश्वरः महाभ्रतो महागणतो महाभूतो महानिधि कुमुदकुन्दरकुन्द पर्जन्य पावनो निलः अमृतांशो अमृतभू सर्वज्ञो सर्वतोमुखः चतुर्तामनः न प्रबोधो चाणूराग्रणशोधनः सहस्राक्षे सप्तजिह्वा सप्तैदा सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अनुग्रहकृतसिद्धो निर्गुणोऽहम् अनृतसोऽसुदस्वास्य प्राज्ञं सोऽहं